शिवस्तुतिः ब्रह्मांड महापुराणे ब्रह्मा विष्णु कृता नमोस्तुते लोकसुरेश देवा नमोस्तुते भूतपते महात्मन् नमोस्तुते शाश्वत सिद्धयोगिने नमोस्तुते सर्वजगत् प्रतिष्ठिता परमेष्ठे परं ब्रह्म त्वक्षरं परमं पदं ज्येष्ठस्त्वं वामदेवश्च रुद्रस्कन्दः शिवः प्रभो त्वं यज्ञस्त्वं वशत्कारास्त्वमोङ्कार परन्तपः स्वाहाकारो नमस्कार संस्कार सर्वकर्मणां स्वदाकारश्च यज्ञश्च व्रतानि नियमास्तथा वेदालोकाश्च देवाश्च भगवानेव सर्वशः आकाशस्य च शब्दस्त्वं भूतानां प्रभवाप्ययः भूमौ गन्धो रसश्चाप्सु तेजो रूपं महेश्वरः वायो स्पर्शश्च देवेश वपुश्चन्द्रमसस्तथा बुद्धौ ज्ञानं च देवेश प्रकृतिर्बीजमेव च संहर्ता सर्वलोकानां कालो मृत्युमयोऽन्तकः त्वं धारयसि लोकांस्त्रिंस्त्वमेव सृजसि प्रभो पूर्वेण वदनेन त्वामिन्द्र त्वं प्रकरोषि वै दक्षिणेन तु वक्त्रेण लोकान् संक्षिपसे पुनः पश्चिमेन तु वक्त्रेण वरुणस्थो न संशयः उत्तरेण तु वक्त्रेण सोमस्त्वं देव सत्तमः एकदा बहुधा देवा लोकानां प्रभवाप्ययः आदित्या वसवो रुद्रा मरुतश्च सहाश्विनः साध्या विद्याधरा नागाश्चारणश्च तपोधनः बालखिल्या महात्मानस्तपसिद्धाश्च सुव्रता त्वत्तः प्रसूता देवेश ये चान्ये नियतव्रता उमा सीतासि नेवाले कुहुर्गायत्र्य एव च लक्ष्मीः कीर्तिर्धृतिर्मेधा लज्जा कान्तिर्वपुस्वदा तुष्टिः पुष्टिः क्रिया चैव वाचां देवी सरस्वती त्वत्तः प्रसूता देवेश सन्ध्या रात्रिस्तथैव च सूर्यायुतानामयुता प्रभावा नमोऽस्तु ते चन्द्रसहस्रगौरा नमोऽस्तु ते वज्रपिनाकधारिणे नमोऽस्तु ते सायकचापपाणये नमोऽस्तु ते भस्मविभूषिताङ्ग नमोऽस्तु ते कामशरीरनाशन नमोऽस्तु ते देवहिरण्यगर्भ नमोऽस्तु ते देवहिरण्यवासते नमोऽस्तु ते देवहिरण्ययूने नमोऽस्तु ते देवहिरण्यनाभ नमोऽस्तु ते देवहिरण्यरेतसे
नमोऽस्तु ते नेत्रसहस्रचित्र नमोऽस्तु ते देवहिरण्यवर्ण नमोऽस्तु ते देवहिरण्यकेश नमोऽस्तु ते देवहिरण्यवीर नमोऽस्तु ते देवहिरण्यदायिने नमोऽस्तु ते देवहिरण्यनाथ नमोऽस्तु ते देवहिरण्यनाद नमोऽस्तु ते देवपिनाकपाणे नमोऽस्तु ते शङ्करनीलकण्ठ नमोऽस्तु ते शङ्करनीलकण्ठ नमोऽस्तु ते शङ्करनीलकण्ठ नमोऽस्तु ते शङ्करनीलकण्ठ। इति ब्रह्मांड महापुराणे ब्रह्मा विष्णु कृता शिवस्तुतिः